सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते अस्य श्रीललितासहस्रनामस्तोत्रमालामन्त्रस्य वशिन्यादिवाग्येवतारुषयः अनुष्टुप्छन्दः श्रीलिता परमेश्वरी देवता श्रीमद्वाग्रुवकूटेति बीजम् मध्यकूटेति शक्तिः शक्तिकूटेति कीलकम् मूलप्रकृतिरिति ध्यानम् मूलमन्त्रेणाङ्गन्यासम् करन्यासञ्च कुर्यात् मम महात्रिपुरसुन्दरी प्रसादसिद्धिद्वारा चिन्तितफलावाप्यर्थे जपे विनियोगः सिन्दूरारुणविग्रहान् त्रिणयनान् माणिक्यमौलि सुरत्तारानायकशेखरान् स्मितमुखी पाणिभ्या मलिपूर्णरत्न चषकन्द्रक्कोत्पलम् बिभ्रतीन् सौम्यान् रत्नगस्त रक्तचरणा ध्यायेत्परामम्बिका करुणान् करुणातरङ्गिताक्षीन् करुना, धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूख्यरहमित्येवाभिभावये भवानी ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीन् हेमाभां पीतवस्त्राङ्करकलितलसद्धेम पद्मां वराङ्गीम् सर्वालङ्कारयुक्तान् सततमभयदां भक्तनक्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतान् सर्वसम्पत्पदात्रीन् Jenna. प्रियाए नमो नमः ओं धनप्रदाने नमो नमः विश्वजन विश्वजनन्ने नमो लक्ष्मी प्रार्थि गौरवन हल् श्री महलक्ष्मी जय मङ्गण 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 गौरवन हल् श्री महालक्ष्मी शुभ मङ्गण श्री महालक्ष्मी शुभ मङ्गण सर्गवे स्मरिसुतिदे चामुण्डेश्वरी शरणु शरण

स्वर्गवीडा स्वतन्त्रता काय दधि जीवन स्मरिसुति दे चामुण्डेश्वरी शरणु शर... I do श्वरि निरुपदि हरसु जय जननी अरसुत बन्दे निन्नया भय निले नेले सलि नन हृदय श्री भुवनेश्वरि चामुण्डेश्वरि निरुपदि हरसो जय जननि अरसुत बन्दे निन्नया भय निले नेले सलि नन हृदय